निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवं उपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पुराकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावसंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिदेवदैत्यकं नराशुभाशुनाशकं नमामि तं विनायकं नरेतरादिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जरं नदादिकापदुद्धरं सुरेश्वरं निरीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं तरेतरोदरं वरं वरेव कष्टमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोऽतिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् अपोलदानवारणं वदे पुराणवारणं विनादकान्तदन्तकान्तमन्तकान्तकार्कजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तरम् दुरन्तरे निरन्तरं वसन्तमेव योगिनम् तमेकदन्तमेकमेव चिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योगं प्रजल्पतीव्रवाचके हृदिस्मरं गणेश्वरम् अरोगतामदोषितां सुसाहितं सुपुत्रतां समाहितायुरश्च भूतिमप्युपैति सोचिरा श्री आदिशंकर भगवान करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तर शतं लक्ष्मण स्तोत्रमिच्छामि रसः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाभक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यान्तरमनोहरं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधिनां नित्यदायकं समस्तदेव संसेव्यामनिमादितसिद्धिदं किमन्त्रभूतेन देवी प्रत्यक्षदायकं सर्वविघ्नहरं समाहितमनस्विनम् अस्य श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य ममालक्ष्मीदेवता श्रीवीरभुवनेश्वरी शक्तिः श्रीमहालक्ष्मी प्रसादसिद्धिर्देवी योगः। वन्दे पद्माकरं प्रसन्नवदनं सौभाग्यदायकं हस्तामलकं मणिग्रहणाविधैभूषितं भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिसेवितां पार्श्वे पङ्कजशङ्खकवन्दनिर्वृतां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलधरां शिवगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनपूजिकरी प्रसीदमाम्यं सर्वयुतिं दिग्निधिं विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां शुचिस्वाहां सदां सुधां धान्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं जदितिं दीप्नां वसुधां वसुधारिणीं नमामि कमलं वातां वामाक्षि गोदरम्भवां अनुग्रहकरां बुद्धिमणमां हरिवल्लभां अनुलोकामृतां दीप्तां शोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोत्तमां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादां विभूतिं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां निधिरां विभूषितां
लक्ष्मी वसुप्रदा शुभां हिरण्यप्राकारां संप्रदनयां जयां नमामि मंगलां देवीं विष्णुपक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रितां दारिद्र्यदंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकालीं ब्रह्म विष्णु शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूत समस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरां यां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुवृत्कमलवासिनी विष्णुमातः क्षीरोदरे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं कमलां शरण्ये त्रिकालज्ञे जपे विद्वान् षण्मासं विजितेन्द्रियः दारिद्र्यदंसिनीं कृत्वा सर्वमाप्नोति यत्ततः देवी नाम सहस्रेषु पुण्यमष्टोत्तरशतम् येन श्रियमवाप्नोति भृगुवारे शतद्वीमान् पठेत् तत्सर्वमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरैकभूतले दारिद्र्यमोचनं नाम स्तोत्रमम्बावरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः भुक्ताविप्लानुभोगानस्य साहित्यमाप्नुतः प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवीं सर्वाभरणभूषितां श्रीलक्ष्मी अष्टोत्तरशतनामसहस्रं सम्पूर्णं महालक्ष्मी माता की जय माता की जय माता की जय विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनमस्कारं शक्ते पौत्रमलक्षणं पराशरात्मजं वन्दे सुधातं कविं व्यासाय विष्णुरूपाय व्यासाय विष्णवे नमो वै ब्रह्मणे वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैष्णवाय उवाच सूत्रधर्मादेशेन आगनादितसर्वशः युधिष्ठिरं पुनरिवाप्यवासिता युधिष्ठिरोवाच विवेकं दैवतं लोके किं वा वेगं परायणं सुवन्तकं ब्रह्मचर्यप्राप्तिर्यमानवाशुवम् को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुजन्म संसारबन्धनात् श्रीविष्णुवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायं सुवर्णमस्य च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं सुवर्णित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतभवोद्भवं शेषमे सर्वधर्माणां धर्मोऽधिकतमो मनः यद्वच्च पुण्डरीकाक्षं सर्वैरक्षेण रसदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महब्रह्म परमं यो परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो विहरितः यः सर्वाणि भूतानि भवन्त्यादिविभागमे यस्मिन् प्रलयविन्यासे पुनरेव विभक्ते तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुवावभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिविपरीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दो दुष्टतरा देवो भगवान् देवकीर्षः अमृतं शुद्धो वेदं शक्तिर्देवकीनन्दनः सामाहुदयं तस्य शान्तदेवी युज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्नं नमामि पुरुषोत्तमम् अस्य श्रीविष्णु दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य
आनंदं परब्रह्मेति योगिः सुदर्शनकालयति निर्बन्धः श्री विश्वरूप इति ज्ञानं श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः श्रीलोकन्वत्प्रदेशे शिवनविलसत्सैकदैवौलिकानां मालाकृता सरस्वस्फटिकमणिनिवैमौक्तिदैर्मण्डिताः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीया पुण्या दरिदरिदकदाचक्रपाणिर्मुकुन्दः भूपादं यस्य नाभिर्यगस्रमिगतिस्रसूर्यवचनेत्रे कर्णावाशाशिरोजोमुखमपिदहनो यस्य वात्सेयमब्धिः अन्तस्यं यस्य विश्वं सुरनरकतो गन्धर्वदैत्यैः चित्रं रम्यचेतं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं समस्तभूतानाम् आदिभूताय रूपते अनेकरूपरूपाय विष्णवे प्रविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सनसीर्यक्षणं सहारवक्षस्थलशोभितौस्तुभं नमामि विष्णुशिरसा चतुर्भुजं छायायां पारिजातस्य येन सिंहासनोपरि आसीनमम्बुदाश्यामं मायदाक्षं अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यं सहितं कृष्णमाश्रये हरि ओम् विश्वं विष्णुर्वशरकारो भूतभव्यभवत्प्रभु भूतभूतभूतभृद्भावो भूतात्मा भूतभावनः विश्वं विष्णुर्वशरकारो भूतभव्यभवत्प्रभु भूतभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो च एव च योगो योगविरामेता प्रधानः पुरुषेश्वरः नारसिंहो बुद्धिमान् केशवः पुरुषोत्तमः सर्वशिवस्थानो भूतादित्यः सम्भवो पावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्तनः अनादिनिधनो दाता गिरातारावुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभु विश्वकर्मा मनस्त्रष्टा सविष्टा सविरो ध्रुवः आग्रहाशासिता कृष्णो लोहिताक्षा प्रदर्शनः प्रभुदादिगुरुभामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञा कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यया सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरक्षितः वृषा कपिरमेयात्मा सर्वयोगाभिनसुतः वसुर्वसुमना सत्या समात्मा संहितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिषुषकः अमृता शाश्वता सानुः वरारोहो महातपः सर्वगा सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदाव्यो वेदायो वेदविद्कविः लोकादक्षा सुरादक्ष धर्मादक्षा कृताकृतः चतुरात्मा चतुर्भुजा चतुरष्टा चतुर्भुजः प्रादिष्टर्भोजनं भोक्ता सहिष्णो जगदादयः अनघो विजयो चेता विश्वयोगिनः पुनर्वसुः उपेन्द्रो वामनाथांशु अमोघः रुचिरोचितः अतीन्द्रः संग्रहः सर्वोरुदाकार्य नमो यमः वेद्यो वैद्यः योगी वीरः माधवो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महागतिः अनेकेषु श्रीमान्
विश्वासो मणिभट्टाय नमो नमः अनिरुद्ध श्रीरामचन्द्रो गोविन्दो गोविन्दपति हरिः हंसा सर्वनो पुजोत्तमः वीरज्ञानावभूता पद्मनाभः प्रजापति अमृता सर्वदृश्यः सन्दाता संविमाश्रयः अजोदर्शन शास्त्रा विषयात्माश्रारिः
उद्योग वियोगः नोमुक्त चक्रगदाधरः वेदस्वाम्यो संरक्षणोषितः वर्णो वारुणो वृक्षा पुष्कराक्षो महामनः भगवान् भगवानग्नि वनमालिकरायः आदित्यो ज्योतिरादित्य सविष्णुति सत्तमः सुधर्मा कर्मकर्षः दारुणो द्रव्यकरः इदं सर्वसर्वदुर्याचो सत्संगानंदो नंदे ज्योतिरात्मा विधेयात्मा संगीत सर्वतक्षुरणेश शासित भूषयो भूषणो भूति विशोकनाशनः भक्तिष्मानचिता पुष्पो विशोदात्मा विशोदनः अनिरुद्धो प्रदीर्घः प्रत्ययमो विक्रमः बालनेमि नमीरः शौर्य शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः कामदेव कामपालः कामे कामकामः अनिर्देशो विष्णो वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म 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 विवर्तनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महावरः महाकर्तृमहायज्ञ महायज्ञो महाहविः सर्वस्तव प्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवासीतकरो वसुरेता वसुकरः वसुप्रदो वासुदेवो वसुर्वसुमनामभिः सद्गति सर्वदा सर्वभूति सूरसेनो यदि श्रेष्ठः सन्निवासा सुयामुनः पूतावासो वासुदेवः सर्वासुनिलयोननः सर्वः तत्पदो युक्तो दुर्गरदापराजितः विश्वमूर्ति महामूर्ति दिष्टमूर्तिरमूर्तिमान् अनेकमूर्तिरवेद शतमूर्ति शताननः एकोनैक समपदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गली वीरः विषमशून्यो युताधीरजगतिनः मान्यो लोकस्वामी त्रिलोकरी सुमेधा मेधोधन्या सत्यमेधाधराधरः वेदो विशोधुधीधरः सर्वशस्त्रपुत्राकरः रघो निग्रहो वैद्रो नैककृतो गदाव्रजः चतुर्मूर्ति चतुर्बाहु चतुर्मुखी चतुरात्मा चतुर्बाबा चतुर्वेदावेकवान् समावर्तो निरुक्तात्मा दुर्जयो दुर्दिक्तमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिणः शुभांगो लोकसारणिः सुगन्धिं सुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतात्मः उद्भव सुंदर सुंदो रत्ननाभ सुलोचनः आर्को वाजनास्मिः जयन्ता सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानिधिः मूलकुन्दः प्रत्यन्यः पापमण्डितः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रदः सिद्धः सिद्धिदिष्यप्रतापनः नैग्रगोद्वरो अश्वशानो भाननिशोदनः सहस्राक्षी सप्तदिक्पा सप्तैध सप्तवाहनः अमोतीरणो अचिन्तो भयकृतभयनाशनः अनन्तोषो गुणो महान् अद्भुतः स्वद्भुतः साक्षात् प्राप्तं शोभक्षवर्धनः भारवृत्करितो योगी योगीशः सर्वकामदः आश्रमश्रवणाक्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमेधात्मः अपराजितः सर्वसखो नियन्त्रः सत्यवान् सत्य सत्यधर्मापरायणः अभिप्रायाद्रियोः प्रीतिवर्धनः विनाशकते रविलोचनः सूर्यः सकितः रविलोचनः अनन्तो तदोद्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विन्यासरामर्षि लोकाधिष्ठानमद्भुतः सनातनातनातमः कपिलः कपिरव्यः स्वस्तिदा स्वस्ति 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 लक्षणः अवरकुण्डली चक्रे विक्रमोचिताशासनः शब्दादिका शब्दसः शिशिरा सर्व
वीरकरः अक्रूरावेशलो दक्षो दक्षिणाक्षमिनाम्बरः विद्वत्तमो वीरभयः पुण्यकीर्तनः उत्तारणो दुष्योमा पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तमितिदिनमन्युपयामः चतुराष्ट्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिरूपो लक्ष्मी सुधिरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासा प्रजाकरः ऊर्ध्वगा सम्पदाचारः प्राणदापणवपनः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरादिकः पूर्ववसत्कदाचारः सविता प्रपितामहः यज्ञो यज्ञप्रतिरुष्ण यज्ञाङ्गो यज्ञवाहनः यज्ञसाधनः यज्ञादग्रे यज्ञभूतम् अन्नमन्ताद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दनाशश्चातिदीक्षः पापनाशनः शङ्खवृन्दनगीचक्रीशाब्दधन्यागदाधरः लताकपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्दनगीचक्रीशाब्दधन्यागदाधरः लताकपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्दनगीचक्रीशाब्दधन्यागदाधरः लताकपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुधो नमैति वनमाली गरीशाची चण्डी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु वनमाली गरीशाची चण्डी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु वनमाली गरीशाची चण्डी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् नाशुभं प्राप्नुयात् विद्यसोमं देहमानवः वेदान्तको ब्राह्मण्याः सिद्धियोगिकैर्भवेत् वैशोधनसमृद्ध्यसुखमाप्नुयात् धर्माधिप्राप्नुया धर्मं भक्ताधिचार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजातिः चाप्नुयात् वृणम् भक्तिमान्यं सुताय सहस्रं वासुदेवस्य विषं प्राप्नोति विक्रम्याति प्राधान्यमेव अतलां श्रियमाप्नोति स्नेहं प्राप्नोति उत्तमं न भयं प्राप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् फलरूपागुणान्वितः रोगार्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत पीतस्थो मुच्येतापन्नापदः दुर्गान्यातिग्रतासु पुरुषः वैष्णवः सुवर्णाः सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्तो वासुदेवापरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधि वयं नैवोपजायते इमं सभामदीयाना श्रद्धा भक्तिसमन्वितः युज्येदात्मा सुखा शान्ति क्रोधो न समाचर्यं न मोहो न शुभामतिः भवन्तीकृतपुण्यानां भक्तानां पुरुषोत्तमे वत्सचन्द्राकनक्षत्रं भक्तिशो पूर्वमोदने भावातु एवस्य वीरेण विश्रुतानि महात्मनः जगद्वसे वर्ततेदं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्यं तेजो बलं धृतिः वासुदेवात्मकन्यामो क्षेत्रं चैतन्य एव च सर्वकामानमाचारः प्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रवृत्तः वितरो देवा महाभूतानि दातवः एकमां तेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्रज्ञ विज्ञानं एतत् सर्वं जनार्दनात् एको विष्णुं महाभूतं पृथग्भूतमनेकशः ये लोकान् व्याप्ता भूतात्मा बुधे विषक्तव्यमेव इमं सर्वं भगवतो विष्णुं भावेन कीर्तनं पठेद्याश्रेण प्राप्तं सुखानि च विश्वेश्वरमनदिदेवं जगतः प्रभुव्यं पठन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमं भक्तानां मनरक्तानां त्राता भव जनार्दनः श्रीभगवानुवाच यो
व्यास उवाच वासनाथ वासुदेवस्य वासिनम् सर्वभूतानि वासोऽपि वासुदेवा नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वती उवाच येनोपयेन लग्ना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैः नित्यं श्रोतुमिच्छामि ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानने ॐ नमः इति नमो वाच नमो सर्वनाथाय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुबाहवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानि देवनिर्मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते येषां नित्यायुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां कर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्तवविचक्षणासिद्धार्थभीता घोरेषु व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु आर्तवविचक्षणासिद्धार्थभीता घोरेषु व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायणा नमोऽस्तुते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि आनन्दं कृष्णं हरे पुष्पसङ्काशं भारतपूरशोभितं रत्नगङ्गणकेयूरं कृष्णं हरे कुटिलालकसंयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरमेवं कृष्णं हरे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं जगद्गुरुं परिपिञ्चावचूडान्नं कृष्णं वन्दे जगद्गुरुं उत्पल्लपद्मपत्राक्षं नीलतीर्मूलसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलिसंयुक्तं पीताम्बरशोभितम् आवक्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां भुजद्वन्द्वं भूमिमाखिलवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्गं महोरस्कं वनमालविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं कृष्णाष्टकमिदं पुण्यं प्रातःकाले कोटिजन्मकृतं पापं स्मरणेन विनश्यति गोविन्द श्रीवेङ्कटेश गोविन्द भक्तवत्सल गोविन्द भागवतप्रिय गोविन्द नित्यनिर्मल गोविन्द निलमेघश्याम गोविन्द पुराणपुरुष गोविन्द पुण्डरीकाक्ष गोविन्द नन्दनन्दन गोविन्द नवनीतचोर गोविन्द गोविन्द हरि गोविन्द गोकुलनन्दन गोविन्द पशुगणपालक गोविन्द पापविमोचन गोविन्द दुष्टसंहार गोविन्द दुरितनिवारण गोविन्द कष्टपरिहारक गोविन्द कष्टनिवारण गोविन्द वज्रमकुटधर गोविन्द वराहमूर्ति गोविन्द गोविन्द हरि गोविन्द गोकुलनन्दन गोविन्द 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 गोवर्धनोद्धर गोविन्द
గోవింద వెంకటరమణ గోవింద సీతానాయక గోవింద సిద్ధజన పాలక గోవింద దరిద్ర జన పోషక గోవింద ధర్మ సంస్థాపక గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద అనాథ రక్షక గోవింద ఆపద్బాంధవ గోవింద శరణాగత వత్సల గోవింద కరుణాసాగర గోవింద కమలదలాక్ష గోవింద కామిత ఫలద గోవింద పాపనాశన గోవింద పాహి మురారే గోవింద శ్రీముద్రాంకిత గోవింద శ్రీవత్సాంకిత గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద ధరణి నాయక గోవింద దినకర తేజ గోవింద పద్మావతి ప్రియ గోవింద ప్రసన్నమూర్తి గోవింద అభయ సతదర్శన గోవింద అవతార గోవింద శంఖచక్రధర గోవింద రారకాలర గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద విరాజ కీర్త గోవింద విరోధి మర్దన గోవింద సారకాంత గోవింద సహస్రనామ గోవింద లక్ష్మీ వల్లభ గోవింద లక్ష్మణాకర గోవింద గోవింద కాంచనాంబరధర గోవింద గరుడ వామన గోవింద గజరాజ రక్షక గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద వానర సేవిత గోవింద భారతి వందన గోవింద ఏడు కొండలవడ గోవింద ఏక స్వరూప గోవింద శ్రీరామకృష్ణ గోవింద రఘుకుల నందన గోవింద ప్రత్యక్ష దేవ గోవింద పరమదయాకర గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద భద్రకవచధర గోవింద వైజయంతిమాల గోవింద గోవింద శ్రీవనయ గోవింద జీవభద్రార్చిత గోవింద విష్ణుక సంస్కృత గోవింద శ్రీపురూప గోవింద శివకేశవీ గోవింద బ్రహ్మాండ రూప గోవింద భక్త రక్షక గోవింద గోవింద హరి గోవింద గోకుల నందన
चन्दनलेपितलिङ्गं पङ्कजमालसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावै भक्तिविदेवतलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवरपुष्पसदार्चितलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं च पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदिते पार्वतीपते हर हर महादेव ब्रोचडिवाड ఏడుకొండల వెంకటరమణ పాలి అంటనే పావన చరణ కామితార్థములను సగడి దేవా మము కావగరావా సప్తగిరులపై వెలసిన వాడ భక్తజనులను బ్రోచెడివాడ ఏడుకొండల వెంకటరమణ పాలి అంటనే పావన చరణ కామితార్థములను సగడి దేవా మము కావగరావా ఉడుపు ఉడుపులను తెచ్చితిమయ్యా ఇచ్చితిమయ్యా వడ్డీ కాసులను తెచ్చితిమయ్యై ఇచ్చితిమయ్యై కరుణ చూపిని దర్శన భాగ్యము చూపవయ్యని దివ్య స్వరూపం కరుణ చూపిని దర్శన భాగ్యము చూపవయ్యని దివ్య స్వరూపం కామితార్థములను సగడి దేవా మము కావగరావా సప్తగిరులపై వెలసిన వాడ భక్తజనులను బ్రోచెడివాడ ఏడుకొండల వెంకటరమణ పాలి అంటనే పావన చరణ కామితార్థములను సగడి దేవా మము కావగరావా నీదు సన్నిధే పెన్నిదిగానే తలచితిమయ్యా నిన్ను చూడగనే భావ్య ప్రపంచం మరచితిమయ్యా నీదు భజనలే విందులుగానే వింటిమయ్య కనుగొంటిమి స్వామి నీదు భజనలే విందులుగానే వింటిమయ్య కనుగొంటిమి స్వామి కామితార్థములను సగడి దేవా మము కావగరావా సప్తగిరులపై వెలసిన వాడ భక్తజనులను బ్రోచెడివాడ ఏడుకొండల వెంకటరమణ పాలి అంటనే పావన చరణ కామితార్థములను సగడి దేవా మము కావగరావా సమబీజం కరవామహే తేజస్వినావధీతమస్తు మా విద్విషావహే ఓం శాంతి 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 जगन्नाथाय मंगलम् ओहिष्टमालिका गंधबंधरजिष्णवे विष्णुचित्तधनुजाय गोदाय नित्यमंगलम् श्रीनगर्य महापूयां ताम्रवर्णोत्तरे तटे श्रीचन्द्रमूलाजां निषडगोपाय मंगलम् शेषो वा शञ्जनादो वा श्रीपदेति सात्विकै
गर्ग्य महाप्राज्ञाय भाष्यकाराय मंगलम् వెంకటరమణ గోవిందా శ్రీమన్శ్రీరంగా శ్రీమన్భద్రవః అనుదినం సంవర్ధయాం నమ శ్రీహీరనాథాయ కుందేన్నగరశర్మణే ప్రసాదలబ్ధపరమప్రాప్త్యే కైంకర్యశాలినే శ్రీశైలేశదయాపాత్రం శ్రీభక్త్యాదిగుణార్ణవం ప్రవణం వందే రమ్యజామాతరం మునిం రామానుజాదివ్యాజ్ఞాన్ ప్రతిభాధముద్రహాన్ శ్రీమంత్రీరంగ శ్రీమన్భద్రవః అనుదినం సంవర్ధయాం నమ శ్రీహీరనాథాయ లక్ష్మీ వెంకటరమణ గోవింద గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద లక్ష్మీనాథరాజనం నమస్తదా క్షమణేకరక్షణం ధనం మదీయం దవమాన పంకజం సదాను సాక్షాత్ సదావున శంకః తదంగజాన బిందాన్